इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। आगामिनी जनगणनायां जातिगणनां समावेष्टुं प्रशासनेन निर्णयः निर्णीतः। भारतं श्वः समारप्स्यमाणस्य मुम्बई नगर्यां प्रथमस्य ऑडियो विजुअल एंटरटेनमेंट वेब्स इत्येतस्य शिखर सम्मेलनस्य आतिथ्यं विधास्यति। CISCE इत्यनेन 10-12 कक्षयोः परिणामाः समुद्घोषिताः। उत्तराखण्डे अद्य अक्षयतृतीयायाः शुभावसरे गंगोत्री यमुनोत्री धाम्नोः कपाटोद्घाटनेन सह पवित्रा पुण्या च चारधाम इत्याख्या प्रसिद्धा यात्रा समारब्धा। अपि च IPL इत्येतस्यां क्रिकेट स्पर्धा मालिकायाम् अद्य सायं चेन्नई सुपर किंग्स पंजाब किंग्स इत्यनयोः दलयोर्मध्ये द्वन्द्वं भविष्यति। अथ वार्ताः विस्तरेण। आगामिनी जनगणनायां जातिगणनां समावेष्टुं प्रशासनेन निर्णयः निर्णीतः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां राजनीतिक कार्यमन्त्रिमण्डल समित्या अस्मिन् विषये निर्णयः प्रतिपादितः। वार्ताहरान् संसूचयता सूचना प्रसारण मन्त्रिणा अश्विनी वैष्णवेन सूचितं यत् जातिगणना अग्रगामी जनगणनायां समाविष्टा भवेदिति। असौ इत्यपि निगदितवान् यत् जनगणना संघस्य विषयो विद्यते। अत्रावधौ कानिचन राज्यानि जातिसर्वेक्षणम् उत्तमरीत्या कृतवन्ति, परञ्च कानिचित् राजनीतिगत मोहकारणेन कृतवन्ति। कई राज्यों ने सर्वे के माध्यम से जातियों की जनगणना की है। जहां कुछ राज्यों ने यह काम सुचारू रूप से संपन्न किया है, वहीं कुछ अन्य राज्यों ने राजनीतिक दृष्टि से और गैर पारदर्शी ढंग से सर्वे किया है। इन सभी स्थितियों को ध्यान में रखते हुए कि हमारा सामाजिक ताना बाना राजनीति के दबाव में न आए, जातियों की गणना एक सर्वे के स्थान पर मूल जनगणना में ही सम्मिलित होनी चाहिए। भारतं श्वः आरभ्य समारप्स्यमाणस्य मुम्बई नगर्यां जियो वर्ल्ड कन्वेन्शन सेन्टर इत्येतस्मिन् स्थले प्रथमस्य ऑडियो विजुअल एंटरटेनमेंट इत्येतस्य शिखर सम्मेलनस्य आतिथ्यं विधास्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना इदं शिखर सम्मेलनम् उद्घाटयिष्यति। अयं चतुर्दिवसीयः कार्यक्रमः श्रव्य दृश्य मनोरञ्जनोद्योगानां भविष्ये चर्चार्थम् एकं वैश्विकं मञ्चं प्रदास्यति। काउंसिल फॉर द इंडियन स्कूल सर्टिफिकेट एग्जामिनेशन CISCE इत्यनेन 10-12 कक्षयोः परिणामाः समुद्घोषिताः। 50,000-2,00,000 विद्यार्थिनः दशम्याः कक्षायाः, तत्रैव 1,50,599 संख्यकाः विद्यार्थिनः 12 कक्षायाः परीक्षाः प्रदत्तवन्तः। दशम्यां कक्षायां 99.37% यावत् छात्रैः उचितं प्रदर्शनं कृतम्। अपरत्र 12 कक्षायाः परीक्षायां छात्राभिः विजयः समधिगतः। 99.45% संख्यकाः छात्राः समुत्तीर्णाः समभवन्। उत्तराखण्डे राज्ये अद्य अक्षय तृतीयायाः शुभावसरे उत्तरकाशी मण्डले भक्तानां कृते गंगोत्री यमुनोत्री धाम्नोः कपाटोद्घाटनेन सह पवित्रा पुण्या च चारधाम इत्याख्या प्रसिद्धा यात्रा समारब्धा। षड्मासात्मिकायाः अस्याः तीर्थयात्रायाः आरम्भः चतुर्णां पूज्यानां हिमालयीय तीर्थानां माध्यमेन आध्यात्मिकरूपेण महत्वपूर्ण यात्रायाः आरम्भः भवतीति वैदिक मन्त्रोच्चार धार्मिकानुष्ठानैः च द्वाराणि उद्घाटितानि। अस्मिन् अवसरे देशस्य विभिन्नेभ्यः भागेभ्यः बहवः श्रद्धालवः प्रार्थनां कृतवन्तः। अत्रावधौ मुख्यमन्त्रिणा पुष्करसिंह धामिना गंगोत्री धाम्नः दर्शनं प्रार्थनां च कृता। पत्रकारैः सह वार्तालापे श्रीधामी अवदत् यत् राज्यप्रशासनेन तीर्थयात्रिणां सुविधायै व्यापकी व्यवस्था अपि कृतास्ति।
आज से 4 धाम यात्रा का शुभारंभ हो गया है। गंगोत्री यमुनोत्री धाम के कपाट आज खुल रहे हैं और पूरी तरह से इस यात्रा का पूरे देशवासियों को प्रतीक्षा रहती है और उसी प्रकार उत्तराखंड वासियों को इस 4 धाम यात्रा को संचालित करने वालों के लिए भी एक महाउत्सव की तरह ये यात्रा होती है। आने वाले जो तीर्थ यात्री हैं, श्रद्धालु हैं, उनकी यात्रा सुरक्षित हो, सुगम हो, सरल हो, बिना किसी परेशानी के हो, के सारे प्रबंध यहाँ पर किए गए हैं। अवधेयास्पदं वर्तते यत् शुक्रवासरे केदारनाथधाम्नः रविवासरे च बद्रीनाथधाम्नः द्वारमपि उद्घाट्यते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। अक्षय तृतीयायाः पुण्यावसरे भक्ताः देशे सर्वत्र पवित्रनदीषु पवित्रावगाहनं कृतवन्तः। परम्परागतानुसारम् अस्मिन् दिवसे विवाहानां संख्या अधिका भवति। एनम् अवसरं निध्याय महाराष्ट्रस्य छत्रपति संभाजीनगरस्य मण्डलप्रशासनेन बालविवाहं निवारयितुं शक्ताः उपायाः कृताः। अस्मिन्नवसरे प्रधानमन्त्री नरेन्द्रमोदी सर्वेषाम् अभिवादनमपि कृतवान्। विधि न्यायमन्त्री एवञ्च भाजपेति दलीयः नेता अर्जुन राम मेघवालः अवदत् यत् पहलगामातङ्क्याक्रमणस्य विषये संसदः विशिष्टसम्मेलनस्य याचनार्थं विपक्षेण पत्रं प्राप्तमस्ति। नवदिल्ल्याम् अस्मिन् विषये वार्ताहराणां प्रश्नस्य प्रत्युत्तरे मन्त्रिणा विज्ञापितं यत् संसदीय कार्यविषयिणी मन्त्रिमण्डलसमितिः अस्मिन् विषये चर्चां करिष्यतीति। एतदतिरिच्य भाजपेति दलम् अद्य समाजवादी पार्टीति प्रमुखे अखिलेश यादवे डॉ भीमराव अम्बेडकर वर्यस्य चित्रं परिवर्त्य कथितरूपेण तस्य अपमानस्य आरोपं प्रख्यापितवत्। समाजवादी पार्टीति दलस्य प्रमुखः एतादृशानां चित्राणां माध्यमेन दलितसमुदायस्य जनानां मतान् ग्रहीतुं प्रयतते इत्यपि श्रीमेघवालः प्रतिपादितवान्। हम आपके माध्यम से कहना चाहते हैं कि बाबा साहब का ऐसा अपमान करके दलित समाज के वोट आप नहीं बटोर सकते। आप भ्रम पैदा करते हो। कांग्रेस के साथ मिलकर के 2024 में आपने भ्रम पैदा किया। संविधान खतरे में है, आरक्षण खतरे में है। वो भ्रम टूट गया। वो हरियाणा में टूट गया, वो महाराष्ट्र में टूट गया, वो दिल्ली में भी टूट गया। इसलिए जो ये पोस्टर है इसकी घोर निंदा करते हैं। दिल्ल्यारक्षि बलस्य भ्रष्टाचाररोधी शाखया ACB इत्यनया आम आदमी पार्टीति दलस्य वरिष्ठनेत्रोः अथ च पूर्वमन्त्रिणोः मनीष सिसोदिया सत्येन्द्र जैन इत्येतयोः विरुद्धं 200 कोटिरूप्यकाणां कथितकक्षानिर्माणप्रवञ्चनायाः विषये एकं प्रकरणं पञ्जीकृतम्। परिवादानुसारम् आपदलस्य प्रशासनस्य कार्यकाले 12,000 वर्गगृहाणां भवनानां च निर्माणेन सह इदं प्रवञ्चना प्रकरणं सम्बद्धमस्ति। एकस्मिन् वक्तव्ये ACB इत्येतस्य प्रमुखः मधुरवर्मा इत्येषः अवदत् यत् 34 व्यावसायिकसङ्घानां कृते अनुबन्धाः प्रदत्ताः, तेषु अधिकांशतः आप इत्यनेन दलेन सह सम्बद्धाः इति अभिज्ञातम्। पश्चिमबंगालराज्ये गतरात्रौ मध्यकोलकातानगरस्य फलपट्टी मछुआ इत्येतस्याः समीपे एकस्मिन् वसतिगृहे जाते अग्निकाण्डे 15 जनाः मृताः। आरक्षिबलेन उक्तं यत् अनेके जनाः उद्धारिताः अपि सन्ति। अग्निकाण्डस्य कारणं नावलोक्यते। कोलकातारक्षायुक्तेन मनोजकुमार वर्मणा उक्तं यत् अस्याः घटनायाः अन्वेषणार्थं विशिष्टदलस्य निर्माणं कृतमस्ति। राष्ट्रपतिः द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्रमोदी च दुरापादितायां घटनायां प्राणहानिविषये दुःखं प्रकटितवन्तौ। राष्ट्रपतिः स्वसन्देशे शोकग्रस्त परिवाराणां सदस्येभ्यः शोकं प्रकटितवती, आहतानां शीघ्रमेव स्वस्थाय प्रार्थनामपि कृतवती। आन्ध्रप्रदेशे सिंहाचलं स्थिते श्रीवराहलक्ष्मीनरसिंहस्वामिमन्दिरे अद्य प्रातःकाले प्रचण्डवृष्ट्यावधौ पङ्क्तिरेखाभित्तेः एकस्य खण्डस्य पतनेन पङ्क्तौ प्रतीक्षारताः 7 जनाः स्वप्राणान् त्यक्तवन्तः, अन्ये च 15 जनाः व्रणिताः। IPL इत्येतस्यां क्रिकेट स्पर्धा मालिकायाम् अद्य सायंकाले MA चिदम्बरम क्रीडाङ्गणे चेन्नई सुपर किंग्स पंजाब किंग्स इत्यनयोः दलयोर्मध्ये द्वन्द्वं भविष्यति। एषा क्रीडा 7:30 समारप्स्यते। इति वार्ताः।